ओम नमः शिवाय। अद्य वयम् अस्माकं सद्गुरु ईशा फौण्डेशन् अत्र आगतवन्तः। प्रातः 6:07 प्रायः वयम् अत्र प्राप्तवन्तः। कोयम्बत्तूर् रैल्वे स्थानकतः 14D बस् यानेन अत्र वयम् आगतवन्तः। भवन्तः भवत्याः यदि कोयम्बत्तूर् रैल्वे स्टेशन् प्रति आगच्छन्ति ततः 14D बस् मध्ये अत्र आगन्तुं शक्यते। अत्र 870 रूप्यकाणि एव बस् चार्ज् भवति उभयोः कृते। अहं मम अर्धाङ्गिनी च अत्र आगतवन्तौ। पुनः अत्र आगत्य अत्र स्नानादिकं कर्तुं व्यवस्था वर्तते। अत्र किं करणीयं, सूर्यकुण्डः चन्द्रकुण्डः इति स्थानकद्वयं वर्तते। तत्र वस्त्राणि मिलन्ति, तत् स्वीकृत्य वयं स्नानं कृत्वा सूर्यकुण्डे अवतीर्य तत्र शिवस्य मूर्तयः भवन्ति, तत्र अभिषेकादिकं कर्तुं शक्यते। पुनः सूर्यकुण्डे स्नानं कृत्वा भैरवी देव्याः मन्दिरं गत्वा तत्र पूजा प्रार्थनादिकं वयं कृतवन्तः। भैरवी इति भैरवस्य पत्नी भैरवी पार्वती माता एव, शिवलिङ्गरूपे तत्र एव मातुः रूपं वर्तते। शिवलिङ्गे एव भवति भैरवी देवी इति। तत्र दण्डवत् प्रणामः एकः क्रमः वर्तते। तत्र पूजादिकं कर्तुम् अवसरः विद्यन्ते। तत्र एतद् दानादिकं दातुम् अभिषेकसेवादिकं वर्तते। पुनः ततः भैरवी देव्याः दर्शनं कृत्वा ध्यानेश्वरलिङ्ग इति तत्र एकः अण्डाकार, एतद् अर्धवृत्ताकार, अण्डाकार नास्ति, अर्धवृत्ताकार विध एकः गर्भगृहे शिवस्य मूर्तिः वर्तते, शिवलिङ्गः। तत् शिवलिङ्गं ध्यानादिकं कृत्वा पूजादिकं कृत्वा वयं ततः इदानीम् आदियोगीश्वरस्य तत्र गच्छन्तः स्मः। अतीव सन्तोषः भवति। यद्यपि अस्माकं प्रयाणे कानिचन क्लेशाः निद्रायां विना आसीत्, यद्यपि अत्र अव्यवस्था, अत्र आगत्य मनः प्रसन्नः जातः। आगमने एव गोमातुः दर्शनम् अभवत्। तत्र गोशाला पूर्वमेव आसीत्। परिसरः आनन्ददायकम् अस्ति। अत्र अत्यन्तः रमणीयः पर्वतक्षेत्रादिकं भवति। एते वैदेशिकाः अत्र तपः आचरन्ति, भारतीयाः वैदेशिकवेशभूषया मत्सदृशाः आनन्देन भ्रमन्ति। पूर्वं भारतीयाः तपस्याम् आचरन्तः आसन्, अधुना तु भारतीयानां गुरुत्वे वैदेशिकाः अपि तपस्याम् आचरन्तः सन्ति। भारतीयाः अपि अत्र तपस्याम् आचरन्तः सन्ति। ते अस्माकम् अपि अपेक्षया आफ्रिकादेशीयाः अथवा वैदेशिकाः अत्र एते गौर्यः नाम गौरवर्णाः अत्र तपस्याम् आचरन्तः सन्ति। अतः अहं तदेव दृष्टवान्, गौर्यः अत्र तपस्याम् आचरन्तः सन्ति। एवम् अन्यस्मिन् विशेषेषु अन्यत्र वयं मिलामः। अहम् आदियोग्याः दर्शनं कृत्वा अन्यः विशेषं दर्शयिष्यामि। शुभदिनम्।